व्यक्तित्व विकास के लिए मंत्र। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। ये श्लोक बल, बुद्धि, ज्ञान, साहस और स्वस्फूर्ति के साकार स्वरूप हनुमान जी की स्तुति गुणगान करने के लिए है और इसका जाप व्यक्तित्व और चरित्र निर्माण के लिए अति आवश्यक है। वायु मुद्रा में इसका जाप निश्चित रूप से अधिक लाभकारी होता है। वायु मुद्रा में दोनों हाथों की तर्जनी उंगलियों के सबसे ऊपर वाले भाग को अंगूठे के सबसे निचले भाग पर ऐसे रखें कि अंगूठे के सबसे निचले भाग का दबाव तर्जनी उंगलियों के सबसे ऊपर वाले भाग पर पड़े। बाकी बची सब उंगलियों को एकदम सीधा रखें। वायु मुद्रा शरीर में वायु के प्रवाह को संतुलित रखती है और एकाग्रता तथा स्थिरता के लिए लाभदायक है। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं
निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्।
बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्।
यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् बुद्धिर्बलं
बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्।
बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्।
बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्।
बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत्
स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं
स्मरणात् भवेत्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगताम् अजाम्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्।